स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमे स्वस्ति नो बृहस्पतिर्दधातु पृषत्स्वां मरुतः कृष्णिर्मातरः शुभं जावानो विदधे कुजग्मयः अग्निर्जिह्वा मनवः सोरक्षसो विश्वेन्नो देवाय वशागमन्य भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाक्षवृजत्राः स्थिरैरङ्गैष्टवागं स्वस्तनो वृजसे महिदेवहितं यदायुः शतमिन्नु शरद अन्ति देवाजित्रानश्चकराजरसन्तरो नाम्बाजतपितरो भवन्ति मानो मध्यारिखतार्गन्तोः अदितिदेवरदितिरन्तरिक्षमयदेर्माता शपिता शपुतः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमयते जनित्वं देवो शान्तिरन्तरिक्षगं शान्तिः पृथ्वी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे जतो जतः समेहसे ततो न अभयं करो सान्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वाष्टशान्तिर्भवतु श्रीमहागणाधिपतये नमः। अक्षतेषु पुष्पं पुष्पेषु सम्मिल्य अक्षत मिला दीजिए, फूल मिला दीजिए।